अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरभाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। मुक्ता मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गथागथानि माला त्रिशोर्मधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवायाः। आमीलिदाक्ष्यमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं बुद्धै भवेन्मभुजङ्गशयाङ्गनाय बाह्वन्तरे मधुचितश्रितकौस्तुभेयाः हारावलीवा हरिनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमवहतु मे कमलालयायः। कालाम्बुदाळिललितोरसिकैढभारे धाराधरे स्फुरति या तडिदङ्घनेव मातुः समस्तजगदां महनीयमूर्तिः भद्राणि में दिशतु भार्गवनन्दनायाः। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाजी मधुमादिनि मन्मथेन मय्या पतेत्तदिह मन्दरमीक्षणार्थं मन्दालसं चमकरालयकन्यकायाः। विश्वामरेन्द्रपदविभ्रमदानरक्षम् आनन्दहेतुरधिकम् उरविद्विषोऽपि ईशन्निषीतुमैषणमीक्षणार्थम् इन्दीवरोदरसहोदरमिन्दिरायाः। इष्टाविशिष्टमतयोऽपि ययातयात्रा दृष्ट्या त्रिविष्टपपदं सुलभं लभन्ते दृष्टिप्रकृष्टकमलोदरदीप्तरिष्ठां पुष्टिं कृषिष्ट मम पुष्करविष्ठरायाः। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्ग शिशौ विषण्णे दुष्कर्मकर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाहः। कीर्तेवधेति गरुडध्वजसुन्दरीति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रथ्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु हेमाम्बुजपीठिकायै नमोऽस्तु भूमण्डलनायिकायै नमोऽस्तु देवादिदयापरायै नमोऽस्तु शार्ङ्गायुधवल्लभायै नमोऽस्तु देवै भृगुनन्दनायै नमोऽस्तु विष्णुरसिस्थितायै नमोऽस्तु लक्ष्म्यै कमलालयायै नमोऽस्तु दामोदरवल्लभायै नमोऽस्तु कान्त्यै कमलेक्षणायै नमोऽस्तु भूत्यै भुवनप्रसूत्यै नमोऽस्तु देवाद्भिरर्चितायै नमोऽस्तु नन्दात्मजवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानविभवानि सरोरुहाक्षी द्वन्द्वन्दनानि दुरिताहरणोद्यतानि मामेव मादरनिशं कलयन्तु मान्ये। यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्थसम्पदः सन्दनोति वचनाङ्गमानसैः त्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते
धवलदमां सुगगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूदिघरि प्रसीद मह्यम्। दिग्गस्थिभिः कनककुम्भमुखावसृष्टा स्वर्वाहिनी विमलचारुजलप्लुदाङ्गीं प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथगृहिणीम् अमृताप्तिपुत्रीम्। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरभाङ्गैः अवलोकय माम् अकिञ्चनानां प्रथमं पात्रम् अकृत्रिमं दयायाः। देवि प्रसीद जगदीश्वरि लोकमाते कल्याणगात्रि कमलेक्षणजीवनाथे दारिद्र्यभीतहृदयं शरणागतं माम् आलोकय प्रदीनं स्तदैरङ्गभाङ्गैः। स्तुवन्ति ये स्तुतिभिरमुभिरन्वहं त्रयीमयी त्रिभुवनमातरं रमां गुणाधिका गुरुतरभाग्यभागिनो भवन्ति ते भुवि बुधभाविताशयाः।